ॐ अथ अभिरामि स्तोत्रम् नमस्ते ललिते देवी श्रीमत्सिंहासनेश्वरी भक्तानामिष्टदे मातः अभिरामि नमोऽस्तु ते चन्द्रमण्डलमध्यस्थे महात्रिपुरसुन्दरी श्रीचक्रराजनिलये अभिरामि नमोऽस्तु ते महाभक्त श्रीराजराजेश्वरी त्वम् अभिरामि नमोऽस्तु ते, ते चन्द्रोदयम् कृतवती ताटङ्केन महेश्वरी आयुद्धेहि जगन्मातः अभिरामि नमोऽस्तु ते सुधाघटेश श्रीकान्ते शरणागतवत्फले आरोग्यं देहि मे नित्यम् अभिरामिनमोऽस्तु ते कल्याणि मङ्गलं देहि जगन्मङ्गलकारिणी ऐश्वर्यं देहि मे नित्यम् अभिरामि नमोस्तु ते राजीवलोचने पूर्णे पूर्णचन्द्रविधायिनि सौभाग्यं देहि मे नित्यम् अभिरामिनमोऽस्तु ते गणेशस्कन्धजननी वेदरूपे धनेश्वरी विद्यां च देहि मे कीर्तिम् अभिरामिनमोऽस्तु ते सुवासिनी प्रिये मातः सौमाङ्गल्यविवर्धिनी माङ्गल्यं देहि मे नित्यम् अभिरामि नमोस्तु सान्निध्यं कुरु कल्याणी मम पूजा गृहे शुभे बिंबे दीपे तथा पुष्पे हरिद्रा कुंकुमे मम अभिरामी संपूर्णम्